वितरन्तो नवसन्देशं कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं घटयामो नवसङ्घटनं रचयामो नवमितिहासं कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं कृत्वा नवदृढसङ्कल्पम् सर्वेभ्यो नमः। सिंहपुर संस्कृत भारत्याः 2021 संस्कृतोत्सवे अन्तिमदिनस्य कार्यक्रमे सर्वेषां हार्दिक स्वागतम्। अद्यतन कार्यक्रमस्य शुभारम्भं ध्येयमन्त्रेण कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक्
वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। मम नाम लक्षणम्। अहं सिंहपुर संस्कृतभारत्याः छात्रा। अद्यतनकार्यक्रमस्य प्रथमांशः मनोरञ्जनकार्यक्रमः। प्रदर्शयितुम् आगच्छति बालकेन्द्रछात्रः कुमारः वैभवः। नमो नमः। कराग्रे वसते लक्ष्मीः, करमध्ये सरस्वती, करमूले स्थिता गौरी, प्रभाते करदर्शनम्. At the tip of the finger resides Lakshmi, goddess of wealth. At the middle resides Saraswati, goddess of knowledge. At the end resides Gauri, goddess of bravery and or valor. This is why when we wake up, we look at our hands first. Dhanyavadaha. अति उत्तम प्रदर्शनं कुमारः वैभवः, धन्यवादः। अग्रिम अंशः नाटकं सत्त्वनिष्ठायै मार्गः, वे फॉर स्पिरिचुअल परफेक्शन इति नाटकं श्री श्रीधर महोदयेन रचितम् अस्ति। सिंहपुर संस्कृतभारत्याः छात्राः प्रदर्शयन्ति। सर्वेभ्यः नमो नमः। संयुक्तसेवा मध्ये कार्यक्रमान् पश्यन्तुं सर्वेभ्यः मम अभिनन्दनानि। वयम् अन्य एकसंस्कृतनाटकेन प्रत्यागच्छामः। एतत् भगवद्गीतायाः 14 अध्यायस्य 5 श्लोकं विचारयति। एतत् नाटकं सिंहपुरस्य श्रीलरचनाम् अस्ति। एतदपि संस्कृतवर्धनाय युवकैः एकं प्रशंसनीयप्रयासम् एव। एतत् नाटके सम्भाजितुं सर्वान् सिंहपुरसंस्कृतभारत्याः छात्राः सन्ति। भवन्तः कृपया नाटकं पश्यन्तु, यावत् वयम् अधिकान् सादृशान् नाटकान् भविष्ये आनयिष्यामः। धन्यवादः। सर्वेभ्यः सुप्रभातम्। प्रथमे प्रार्थना। सीते, अत्र आगत्य प्रार्थनां वदतु। सर्वे उत्तिष्ठन्तु। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णुपदमवाप्नोति भयाशोकादिवर्जितः। उत्तमम्। उपविशन्तु। पूर्वकक्षायाः पाठं सर्वे अभ्यासं कृतवन्तः इति अहं मन्ये। तत्विषये किञ्चित् प्रश्नं पृच्छामि। मीरे, अध्यायस्य शीर्षकं किम्? क्षेत्रक्षेत्रज्ञविभागयोगः महोदय। उत्तमं मीरा। सीते, अध्यायस्य क्षारं वक्तुं शक्यते वा? मानवाः स्थूललोके भिन्नभिन्नप्रकृतिविषयेषु प्रतिबद्धाः सन्ति। ज्ञानविकासैः च तानि दृढनिष्ठानैः एव स्थूललोकात् मुक्तिं प्राप्तुं शक्नुवन्ति।
अति उत्तमम्, अति उत्तमम्। अस्तु, अद्य भगवद्गीतायां नूतनपाठं पश्यामः। एतत् 14 अध्यायः अस्ति। एतत् गुणत्रयविभागयोगः इति कथ्यते। प्रथमे नूतन अध्यायस्य क्षारम् आलोचयामः। एतत् अध्याये सृष्टिप्रकारैः प्रति किञ्चित् अधिकं पश्यामः। अध्यायस्य 5मः श्लोकः एतद् भवति। सत्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम्। श्लोकस्य अनुरूपेण मनः 3 दशाः सन्ति। ते सत्व, रजस्, तमस् भवन्ति। अतीते अनेकाः मुनयः इदानीम् अविजयन्तः। सत्वगुणेः एव अस्माकं मनांसि स्थापयितुं प्रयत्नं कुर्वामः इति मुनयानाम् उपदेशाः। अस्तु, इदानीं स्वल्प उदाहरणानि पश्यामः। मीरे, भवत्याः एतत् सप्ताहस्य किञ्चित् अपूर्वं च विनोदं प्रसङ्गं वदतु। आम् महोदय, गतबुधवारे अहम् एकं वेगिनपोटलम् अलभे। तत्पश्चात् क्षम्यताम्, अत्र मीरा का एकं वेगिनपोटलम् अस्ति। अहमेव मीरा। कुतः आगच्छति? एतत् एकः प्रतियोगिता संस्थायाः आगच्छति इति अहं मन्ये। भवती किञ्चित् प्रतियोगितायां गमितवती वा? अस्तु, 4 सप्ताहपूर्वम् एकं संयुक्तसंस्कृतप्रतियोगितां गमितवती, परन्तु तत् संमितदिनमेव समाप्तम् अभवत्। तदानीम् एतत् पुरस्कारं भवेत्। कृपया अत्र हस्ताक्षरं कुर्वतु। हो, मीरा भगिनी, तस्याः प्रतियोगितायां सहभागं श्लाघनीय। तस्याः परिणाममपि बहु सम्यक् अभवत्। भवतीमपि पुरस्कारं दत्तुं निर्णयितवन्तः। अतः एकः सुवर्णपत्रं पुरस्काररूपेण उपदेशेन सह प्रेषयितवान्। कृपया स्वीकरोतु। कृपया उपदेशान् सावधानेन पठतु। भाग्यम् अग्रे भवति। पत्रस्य प्रयोगं योनिषरूपेण कृत्वा उपकुर्वतु। कोऽपि शङ्का अस्ति चेत् अस्माकं राजनमहोदयेन सम्पर्कं कुर्वतु। हो, एतदेकः विपणीक्रिययुक्ति एव। अन्य एकः अनिष्टः पत्रः, समयनाशनमेव। किमर्थं क्षिपं कुर्याम्? इदानीं मम बन्धुं ददामि। सः कानि पुस्तकानि लिप्सते। भाग्यं यतताम्। बहु रुचिकरप्रसङ्गं मीरा। वेगिनपोटलम् आगन्तुं क्षणं भवत्याः मनः तमस्दशायाम् अभवत्। अतः कोऽपि चेष्टां न अकरोत्। मान्दज्ञानौ तमस्दशायाः लक्षणौ स्तः। परन्तु किञ्चित् समयं पश्चात् भवत्याः बन्धुं सहायतां कर्तुं चिन्तयति खलु?
तत्क्षणं भवत्याः मनः सत्त्वदशायां परिणमितुम् आरब्धः। एतस्मात् मनसः दशां मनविचारेण सदा परिवर्तः इति जानामः। अस्तु, अन्य एकः उदाहरणं पश्यामः। महेशः, भवतः एतत् सप्ताहस्य किञ्चित् अपूर्वविनोदौ प्रसङ्गं वर्णयतु। गतसोमवारम् अहमपि एकं वेगिनपोटलम् हलबे। तत्पश्चात् अत्र महेशः कः? एकं वेगनपोटलम् अस्ति। अहमेव महेशः अस्मि। कुतः आगच्छति? एतत् स्थानीयकार्यालयात् आगच्छति। कृपया अत्र हस्ताक्षरं कुर्वतु। महेश महोदय, संयुक्तसंस्कृतप्रतियोगितायां भवान् सम्यक् रूपेण कृतवान्। भवन्तमपि पुरस्कारं दातुं निर्णयितवन्तः। अतः पुरस्कारमेकं सुवर्णपत्रम् उपदेशेन सह प्रेषयितवान्। कृपया स्वीकरोतु। कृपया उपदेशान् सावधानेन पठित्वा पत्रस्य प्रयोगं योनशरूपेण कुर्वतु। भाग्यम् अग्रे भवति। कोऽपि शङ्का अस्ति चेत् अस्माकं राजनमहोदयेन सम्पर्कं कुर्वतु। एतत् विषयं रुचिकरः भवति। अधिकम् अनुसन्धेयम्। नमो नमः। राजन् महोदयेन वक्तुं शक्नोमि वा? अस्तु महोदय, अहमेव राजन्, कृपया वदतु। मम नाम महेशः। अहं भवतः कार्यालयात् एकं वेगिनपोट्टलम् अलभे। पोट्टले एकः सुवर्णपत्रं पुरस्काररूपेण प्राप्तवान्। उद्मत्तः अनुभवामि। तत् सुवर्णपत्रात् कति लभे महोदय? प्रथमे मम शुभकामनां स्वीकरोतु। भवतः नगरे 3 छात्राः एतादृशान् पुरस्कारान् लब्धवन्तः। तेषु भवान् एकः। तत् पत्रम् एकः उद्धारपत्रः भवति। उद्धारपत्रस्य उद्धारमर्यादा नास्ति। वित्तधनानां प्रत्यर्पयितुमपि न अपेक्षिता। परन्तु स्वर्णपत्रं स्वीकृताय वित्तकोशे पञ्जीकरणीयम्। पञ्जीकरणात् पत्रस्य प्राबल्यम् एकपक्ष एव। उत्सर्गाय अपि भुनक्तुं शक्यते। वृत्तसङ्कटनान् एव पत्रं प्रयोगितुं शक्नोति। आपणान् सूचिः उपदेशान् वर्तते। अन्य किञ्चित् सन्देहमस्ति चेत् मम कार्यालयम् आगच्छतु। भवन्तं सहायतां कर्तुं प्रसन्नं भविष्यामि। उद्धारमर्यादा नास्ति वा? अस्तु अस्तु अस्तु, धन्यवादः राजन् महोदय। भोः महेशः, व्यस्तः दृश्यते। भोः सज्जनमित्र सतीशः, आगच्छतु आगच्छतु, महान् समाचारः। अहमेकं पुरस्कारं प्राप्तवान्। आकर्षकः खलु? भोः, महान्तं समाचारं। पुरस्कारेण किं कर्तुं चेतसि? पत्रस्य उद्धारमर्यादा नास्ति। अतः चलदूरध्वनि चित्रक्रीडानां पूर्णान् उपसाधनान् क्रीणितुं शक्नोमि। तव अपि किञ्चित् इच्छति चेत् क्रीणामि। वदतु। उपचाराय धन्यवादः। किञ्चित् बृहन्तं चिन्तय भोः। आवां
प्रवेशवर्गे शिक्षितुं सुभाषितं स्मारयितुम् इच्छामि। छायामन्यस्य मन्यस्य कुर्वन्ति छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यापि परार्थाय वृक्षा सत्पुरुषायैव। भो, आम् स्मरामि। आचार्यः विवरणे व्याख्यायितवान्। वृक्षसूर्यो सादृशं सज्जनः सर्वदा अपराय तस्य वर्तनान् व्ययति। उत्तमं भोः, त्वम् एकः संस्कृतप्रियः सज्जनः इति प्रमाणितः असि। अतः सुभाषितस्य अनुसरणेन संस्कृतस्य वर्धनाय त्वम् अपि किञ्चित् उपकरोतुं शक्यसे खलु? कथं मम विचारम्? श्रेष्ठः विचारः भो, मया तत् विचारं न आगतः। अतः तव मैत्रके गर्वितः अनुभवामि। मम पिता संस्कृतभारत्याः कार्यकर्तां जानाति। मम पितरं संस्कृताय विशालराशिं वितरणं कर्तुम् अनुरोदयामि। एतेन मम पितुः आयकरमपि न्यूनं भवेत्। इदानीं क्रीडितुं गच्छावः वा? बहु रुचिकर प्रसंगं महेशः। सतीश, भवतः समर्थनमपि श्लाघनीयः। भवान् एकः विशेष सन्देशं दत्तवान्। अहं परः व्याख्यामि। इदानीं प्रसंगं परिशीलयामः। महेश, पुरस्कारं प्राप्तुं क्षणं भवतः मनः रजस्दशायाम् अभवत्। भावः च अभिलाषः रजस्दशायाः लक्षणौ स्तः। परन्तु यदा सतीशः अन्यमार्गं गीतरूपेण सूचयितवान्, भवतः मनसः सत्त्वदशां परिणमितुम् आरब्धः। अत्र अपि मनसः दशायाः मनविचारेण परिवर्तः इति पुनः अपश्याम। अतः सर्वदा मुनयः उपदेशैः मनसां सत्त्वगुणान् स्थापयितुं प्रयत्नं कुर्वामः इति। एतत् 14 अध्यायस्य शिक्षामपि। आचार्य, मनः अतीव चञ्चलः भवति। तदा कथं मनः निषेधाय सत्त्वदशां स्थापयितुं शक्यते? उत्तमप्रश्नः। इदानीम् एतत् सुलभं नास्ति, परन्तु कठोरपरिश्रमेण एतद् असाध्यमपि नास्ति। सतीशः तव अतीव साधुमित्रं भवति। सः सद्विचारेण तव मनः आरोधयत्। अतः एव सज्जनस्य संसर्गम् अति महत्त्वपूर्णः भवति। गतमासे सज्जनपुरुषस्य प्रति एकं सुभाषितं पाठयितवान्। कोऽपि अनुस्मरन्ति वा? अहं स्मरामि आचार्यः। अस्तु, वदतु। सज्जनस्य गुणवत्ता एतत् सुभाषिते विस्तर्यते। सुजनो न याति विकृतिं परहितनिरतो विनाशकालेऽपि। छेदेऽपि चन्दनतरु सुरभयति मुखं कुठारस्य। उचितः। अति उत्तमं सीता। सज्जनः चन्दनवृक्षेण समानं सर्वदा परोपकारैः एव चिन्तयति। एतत् श्लाघनीयः। अतः एव अस्माकं पूर्वजाः सज्जनानां संसर्गेषु स्थातुं ज्ञापयितवन्तः। महेशसतीशौ एतस्यै समुदाय उत्तम उदाहरणौ भवताम्। महेश, अवगतं वा? आम् आचार्य, अवगतं। धन्यवादः। अस्तु, भवतामपि अवगतम् इति अहं मन्ये।
अद्यतनवर्गम् अत्र स्थगयामः। आगामीवर्गे प्रत्येकश्लोकार्थौ पश्यामः। इदानीं शान्तिमन्त्रं वदामः वा? ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। धन्यवादः श्रीधर महोदय, छात्राः च। इदानीं संगम हिंदी मैगजीन् ग्रुप् सिंगापुर प्रस्तुतिं कुर्वन्ति सङ्गीतं। तदनन्तरं विशेषभाषणं महाकाव्यमिति विषयस्य उपरि प्रोफेसर् राधावल्लभ त्रिपाठी भाषणं करोति। नमस्कारं। सिंगापुरस्य संस्कृतभारत्या समायोज्यमाने अस्मिन् संस्कृतसप्ताहे सिंगापुर संगमाय भागग्रहणाय अवसरः प्रदत्तः। एतदर्थम् अहं सन्ध्या सिंह अतितरां कृतज्ञतां ज्ञापयामि। आदौ तावत् सिंगापुर संगम पक्षतः आराधना झा श्रीवास्तव वर्या गोस्वामी तुलसीदास विरचितं रुद्राष्टकं स्वरबद्धं विधाय प्रस्तौति। नमस्कार, मैं आराधना झा श्रीवास्तव संगम सिंगापुर हिंदी संस्था और सिंगापुर संगम हिंदी पत्रिका की ओर से संस्कृत भारती को इस आयोजन के लिए बहुत बहुत शुभकामनाएं दे रही हूँ। नमामि शमिशान निर्वाण रूपम विभुं व्यापकं ब्रह्मवेद स्वरूपम् निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम् निराकारमोङ्कार मूलं तुरीयं गिराज्ञानगोतीतमीशं गिरीशम् करालं महाकालकालं कृपालं गुणागार संसारपारं नतोऽहम् तुषाराद्रिसङ्काशगौरं गभीरं मनोभूतकोटिप्रभाश्रीशरीरम् स्फुरन्मौलिकल्लोलनीचारुगङ्गा लसद्बालबालेन्दुकण्ठे भुजङ्गा चलत कुण्डलं भ्रू सुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालम् मृगाधीशचर्माम्बरं मुण्डमालं
प्रियं शङ्करं सर्वनाथं भजामि। प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशम्। त्रयः शूलनिर्मूलनं शूलपाणिम् भजेऽहं भवानीपतिभावगम्यम्। कलातीतकल्याण कल्पान्तकारी सदा सज्जनानन्ददाता पुरारी। चिदानन्द सन्दोह मोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी। न यावत् उमानाथ पादारविन्दम् भजन्ति ह लोके परे वा नराणाम्। न तावत् सुखं शान्ति सन्तापनाशम् प्रसीद प्रभो सर्वभूताधिवासम्। न जानामि योगं जपं नैव पूजां नतोऽहं सदा सर्वदा शम्भुतुभ्यम्। जराजन्म दुःखोघतातप्यमानम् प्रभो पाहि आपन्नमामीश शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतोषये ये पठन्ति नरा भक्त्या तेषां शम्भुः प्रसीदति। इति श्री गोस्वामी तुलसीदास कृतं श्री रुद्राष्टकं सम्पूर्णम्। धन्यवाद। अथ वयं सुप्रतिथ संस्कृत विदुषां प्राध्यापकानां अनुवादकानां आचार्य राधा वल्लभ त्रिपाठिनां स्वागतं कुर्मः। एते महोदया राष्ट्रीय संस्कृत संस्थानस्य पूर्वकुलपतयः सन्ति। नाट्यशास्त्रे साहित्यशास्त्रे च स्वकीय मौलिक योगदानस्य कृते एते सुविदिताः सन्ति। एतैः 70-शतं पुस्तकानि 30-उत्तर-200 शोधपत्राणि च प्रणीतानि। एतैः 30 संस्कृतनाटकानां हिंदी भाषायाम् अनुवादः कृतः। संस्कृते हिन्द्या च मौलिक साहित्य सर्जनाय अपि त्रिपाठी महाभागाः प्रसिद्धाः सन्ति। उभयोरपि भाषयोः एतैः नैके उपन्यासाः, कथासङ्ग्रहाः, नाटकानि, निबन्धाश्च प्रणीताः। एते महोदया 30-अधिके राष्ट्रीय अन्ताराष्ट्रीयश्च पुरस्कारैः सम्मानिताः सन्ति। सिङ्गापुर संगमस्य विशेषम् आग्रहं स्वीकृत्य आचार्य राधा वल्लभ त्रिपाठिनः सिङ्गापुरे आयोज्यमानस्य संस्कृत सप्ताहस्य कृते समयं दत्तवन्तः। एते संस्कृत महाकाव्यानां परम्परा इति विषयमधिकृत्य व्याख्यानां करिष्यन्ति। वयम् एतेषाम् अत्यन्तं हृदयेन कृतज्ञाः स्मः। नमो नमः। सिंगापुर देशवासिनां वा सर्वेषां प्रवासी भारतीयानां च अहं सादरम् अभिनन्दनं करोमि। येषाम् उपक्रमः अयं संस्कृतमहोत्सवः समायोज्यते। अत्यन्तम् उत्साहेन निष्ठया संस्कृतस्य
समाराधकैः अयम् उत्सवः समायोज्यते। सर्वथा मम वर्धापनानि सन्तु। अस्मिन् अवसरे मया संस्कृतमहाकाव्यानां परिचयः इति विषयम् अवलम्ब्य किञ्चित् वक्तव्यम्। महान् अयं विषयः वर्तते। प्रायशः 500 वर्षाणाम् अवधौ संस्कृतमहाकाव्यानाम् इतिहासः प्रसृतः वर्तते। मोर् देन् 5000 years। तत्र सहस्रशो महाकाव्यानि लिखितानि। यदि अहं केवलं तेषां नामानि गणयामि तर्हि केवलं नामगणनायामेव होरापर्यन्तः कालः व्यतीतः स्यात्। अतएव संक्षिप्य प्रमुखानां महाकाव्यानां परिचयः मया प्रस्तूयते। आदौ तावत् रामायणं महाभारतं च। एते द्वे महाकाव्ये आर्षमहाकाव्ये इति व्यपदिश्येते, कथ्येते वा। ऋषिणा प्रणीतं काव्यम् आर्षं काव्यम्। एतयोः काव्ययोः प्रणेतारौ ऋषि आस्ताम्। सामान्याः कवयः एतेषां प्रणेतारः न सन्ति। सामान्य कविना रामायणं न लिखितं, महाभारतं न लिखितं, ऋषिणा प्रणीतम्। अतएव ऋषिकविः इति काचन महती कोटिर्वर्तते। सर्वे कवयः ऋषयो न भवन्ति। केचन कवयः स्वप्रतिभया काव्यरचना काले ऋषिपदं प्राप्नुवन्ति, किन्तु सर्वे स्वभावतः ऋषयो न भवन्ति। एतयोः महाकाव्यो ये कवयः सन्ति, भगवान् वाल्मीकि व्यासो वा, एतौ द्वौ अपि ऋषि वर्तेते। अतएव अत्र किमपि वैशिष्ट्यं वर्तते रामायणे महाभारते च। समग्रस्य भारतदेशस्य भूतं भविष्यं वर्तमानं च अत्र कीर्तितं। भारतीया संस्कृतिः अत्यन्तमेव समुज्ज्वलरूपेण अत्र प्रदर्शिता वर्तते। अतएव युगयुगेभ्यः प्रेरणास्पदं वर्तते वाल्मीकेः रामायणं। रामस्य चरितं तेन तथा तत्र उपनिबद्धं यत् अस्माकं भारतीयानां कृते आदर्शभूतं वर्तते। मर्यादा पुरुषोत्तम रूपेण तेन तथा रामस्य चरितं वर्णितं। तथैव सीतायाः तादृशं चरित्रं वाल्मीकिना रामायणे निरूपितं, येन सर्वे वयम् उपजीवामः, प्रेरणां प्राप्नुमः। महाभारतं तत्र भगवता व्यासेन कौरवाणां पाण्डवानां च महायुद्धं वर्णितं, किन्तु वीररसप्रधानं महाकाव्यम् एतन्नास्ति। वीररसः तत्र बहुधा वर्तते, रौद्ररसोऽपि वर्तते युद्धस्य वर्णनेषु, किन्तु शान्तरसे पर्यवसानं भवति। युद्धं भयावहं भवति, युद्धेन सर्वनाशः जायते, अतएव युद्धं न करणीयम् इति प्रेरणा तत्र महाभारतं भारतीयानां कृते ददाति। विश्वस्य कृतेपि इयं प्रेरणा तत्र सन्निहिता वर्तते। अतएव शान्तेः सन्देशः। श्रीकृष्णः तत्र शान्तिसन्देशवाहकः चित्रितः वर्तते। सनातनतत्त्वरूपेण श्रीकृष्णस्य तत्र स्वरूपं भव्यं वर्णितं वर्तते। एतादृशं महाकाव्यं विश्वस्य बृहत्तमं महाकाव्यं, द लार्जेस्ट एपिक पोयम इन द वर्ल्ड लाइब्रेरी, एतादृशं महाकाव्यं महाभारतं वर्तते। 1,00,000 श्लोकाः तत्र सन्ति। रामायणे 24,000 श्लोकाः, 24,000 श्लोकाः तत्र सन्ति। ते बृहत्तमे महाकाव्ये अस्माकं भारतीयसाहित्यस्य स्तः समग्रं भारतीयसाहित्यं, भारतस्य यद्यत् साहित्यं वर्तते तत्सर्वं रामायणेन वा महाभारतेन वा प्रेरितं वर्तते इति अत्र विस्तारस्य अवसरः नास्ति। कथं न केवलं संस्कृतस्य महाकवयः, अन्यासां भाषाणामपि महाकवयः रामायणेन महाभारतेन वा प्रेरिताः इति विस्तरेण विवेचनं कर्तुं शक्यते। किन्तु तत् परिहृत्य रामायणानन्तरं महाभारतानन्तरं पाणिनिना जाम्बवती जयः पाताल विजयो वा इति महाकाव्यं प्रणीतम् आसीत्। तत् महाकाव्यं
नैव प्राप्यते। पाणिनेः समयः 500 ईसातः पूर्वं 5th century BC इति तस्य समयः कैश्चित् विद्वद्भिः मन्यते। अन्येषां मतेन 700 वर्षाणि ईसा पूर्वं 7th century BC इति तस्य समयः मन्यते। तस्य महाकाव्यं नैव प्राप्यते। केचन श्लोकाः पाणिनिना विरचिताः सुभाषितसङ्ग्रहेषु प्राप्यन्ते। तेन ज्ञायते यदसौ यथा महान् वैयाकरणः विश्वस्य सर्वोत्तमं वैज्ञानिकं व्याकरणं तेन प्रणीतं। तस्य मस्तिष्कं कंप्यूटर सदृशं सङ्गणक सदृशं तस्य मानसम् आसीत् इति आधुनिकाः अपि गवेषकाः वैज्ञानिकाः मन्यन्ते स्वीकुर्वन्ति। सः पाणिनिः महाकविरपि आसीत्, किन्तु दुर्भाग्यवशात् तस्य महाकाव्यं नैव प्राप्यते। पाणिनेरनन्तरं वररुचिः कात्यायनो वा असौ अपि महान् वैयाकरणः आसीत्। पाणिनिः कात्यायनो वररुचिर्वा पतञ्जलि इति व्याकरणशास्त्रपरम्परायां मुनित्रयी कथ्यते। एते त्रयः मुनयः व्याकरणशास्त्रपरम्परायाः सन्ति। पाणिनिरपि महाकविर्वर्तते, वररुचिः कात्यायनोऽपि महाकविर्वर्तते। तस्य स्वर्गारोहणं नाम महाकाव्यम् आसीत्, तदपि महाकाव्यं नैव उपलभ्यते। यावन्ति महाकाव्यानि संस्कृते उपलभ्यन्ते तेषामपि संख्या सहस्रशो वर्तते, किन्तु यावन्ति महाकाव्यानि विलुप्तानि तेषां संख्या ततोपि अधिकतरं स्यात्। यतोहि अस्माकं प्रचुरं साहित्यं नष्टं जातं। क्वचित् ये आक्रान्तारः आसन् तैः ग्रन्थागाराः अस्माकं दाहिताः। कालकवलितमपि बहु साहित्यं जातं, तो बहुसंख्यं अस्माकं महाकाव्यानि नष्टानि सन्ति। पाणिनेः महाकाव्यं नैव लभ्यते, वररुचेः महाकाव्यं नैव लभ्यते। पाणिनेरनन्तरं वररुचेरनन्तरं महाकविः कालिदासः प्रादुर्भूतः। प्रथमशतकम् ईसा पूर्वं 1st century BC इति अस्मन्मतेन तस्य समयः वर्तते। विक्रमादित्यः तत्र विक्रम संवत् प्रवर्तकः उज्जयिन्यां शास्ति स्म, शासनं करोति स्म। तस्य समये कालिदासः प्रादुर्भूतः। तेन 7 काव्यानि विरचितानि, 3 नाटकानि रूपकाणि वा, 2 खण्डकाव्ये, 2 महाकाव्ये च। महाकाव्येषु रघुवंशः कुमारसम्भवं च इति 2 महाकाव्ये कालिदासस्य वर्तेते। कुमारसम्भवे भगवत्याः पार्वत्याः चरित्रम् अत्यन्तमेव प्रेरणास्पदं चरित्रं कालिदासेन वर्णितम्। नायिका प्रधानम् इदं महाकाव्यं वर्तते। इदं प्रथमतया नायिका प्रधानस्य महाकाव्यस्य सृष्टिः कालिदासेन कृता। वस्तुतः कालिदासेन यद्यत् कृतं तत्र सर्वस्मिन् नवीनता वर्तते। कालिदासः संस्कृतसाहित्योपवने वसन्तस्य अग्रदूतः वर्तते। नवीनं तेन सर्वथा संस्कृतसाहित्यस्य समग्रं परिदृश्यं विहितम्। अतएव स्त्रीणां कृते, भारतीयनारीणां कृते अत्यन्तं प्रेरणास्पदं चरित्रं कालिदासेन पार्वत्याः अत्र चित्रितं वर्तते। पार्वत्याः जन्म हिमालयस्य कन्या सा वर्तते। आदौ हिमालयस्य वर्णनं प्रथमे सर्गे कालिदासेन अत्र विहितम्। 8 सर्गाः अत्र सन्ति। महाकाव्यानां विभाजनं सर्गेषु भवति। यथा चैप्टर्स् अध्यायाः भवन्ति ग्रन्थे, तथैव महाकाव्ये सर्गाः भवन्ति। रामायणस्य विभाजनं तु काण्डेषु जातं, महाभारतस्य विभाजनं पर्वसु जातं। तत्र 18 पर्वाणि सन्ति, किन्तु तदनन्तरं प्रायशः महाकाव्यानां विभाजनं सर्गेषु भवति। कुमारसम्भवे 8 सर्गाः सन्ति। 8 सर्गाः सन्ति। प्रथमे सर्गे हिमालयस्य अत्यन्तमेव भव्यं रमणीयं च वर्णनं विहितम्। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधिवगाह्य स्थितः पृथिव्या इव मानदण्डः। पृथिव्याः मानदण्डसदृशः मेजरिंग पैरामीटर सदृशः हिमालयः समग्रामपि धरतीं
मातुं समग्रापि धरती मातुं शक्यते मापयितुं शक्यते एतावद् उत्तुङ्गः हिमालयः राराजते उत्तरस्यां दिशि देवतात्मा देवस्वरूपः पूज्यः एतादृशः हिमालयः पर्वतः उत्तरस्यां दिशि वर्तते पूर्वापरौ तोयनिधि वगाह्य पूर्वस्यां दिशि सागरः वर्तते पश्चिमायां दिशि सागरः वर्तते तो पूर्वतः पश्चिम दिग् यावत् प्रसारः हिमालयस्य एतादृश उत्तरदिशि वर्तते एतावान् विस्तीर्णः असौ वर्तते हिमालयः पर्वतः तत्र के वनचराः सन्ति कथं भागीरथी तत्र प्रवहति भागीरथी निर्झरसीकराणाम् ओढामुः कम्पितदेवदारुः यद्वायुरन्विष्टमृगैः किरातैः रासेव्यते भिन्नशिखण्डिवरः भागीरथी तत्र निस्सरति हिमालयात् तो तस्याः लहरी स्पृष्ट्वा यः पवनः प्रवहति तस्य प्रवाहेण देवदारूणां शाखाः कम्पन्ते शिखण्डिनां मयूराणां च बर्हाणि विभिन्नानि भवन्ति मयूरपिच्छानि तत्र भिन्नानि भवन्ति इति एतादृशानि प्रकृतेः अत्यन्तमेव निसर्गस्य अत्यन्तमेव रमणीयं चित्रं हिमालयस्य तत्र परिसरं वर्णयता महाकविना कालिदासेन अत्र उपस्थापितं वर्तते। अस्मिन् हिमालयो नाम राजा शास्ति तस्य भार्या मैना वर्तते। अनयोः दम्पत्योः पार्वती नाम कन्या उत्पन्ना। पार्वत्याः जन्म तस्याः बाल्यक्रीडा तस्याः बाल्यावस्था अस्याः अत्यन्तमेव स्वाभाविकं मनोहारि वर्णनं कालिदासेन अत्र विहितम्। अनन्तरं यौवन दशाम् असौ पार्वती प्राप्तवती। उन्मीलितं तूलिकयेव चित्रं सूर्यांशुभिर्भिन्नमिवारविन्दं बभूव तस्याश्चतुरस्रशोभि वपुर्विभक्तं नवयौवनेन। यथा स्केच चित्रं तूलिकया वर्णसंयोजनेन उन्मीलितं जायते रेखाचित्रे यदि वर्णानां रङ्गानां संयोजनं विहिते तत् कथं प्रस्फुटितं उन्मीलितं भवति रेखाचित्रं वर्णानां विन्यासेन तादृशमेव पार्वत्याः शरीरं रेखाचित्रसदृशं बाल्यदशायाम् आसीत्। यौवने समुपागते तत् वर्णसंयोजनेन उन्मीलितं चित्रमिव उन्मीलितं सञ्जातम् इति उपमा अत्र प्रदत्ता। कालिदासस्य उपमा अत्यन्तमेव विख्याताः सन्ति। पार्वत्याः स्मितं मुस्कान् स्माइल् अत्र वर्णितं। पुष्पं प्रवालोपहितं यदि स्यात् मुक्ता फलं वा स्फुटविद्रुमस्थम् ततोऽनुकुर्यात् विशदस्य तस्यास्ताम्रोष्ठपर्यस्तरुचः स्मितस्य। यदि पुष्पं प्रवालमणौ मूंगा प्रवालमणौ यदि स्थाप्येत मुक्ताफलं विद्रुममणौ यदि स्थाप्येत तादृशी आभा यदा प्रस्फुटति सा आभा कदाचित् पार्वत्याः स्मितस्य अनुकरणं कुर्यात् इति एतादृशी कल्पना उत्प्रेक्षा अत्र विहिता वर्तते। इयं पार्वती न केवलम् असाधारणरूपवती वर्तते किन्तु अत्यन्तमेव पुण्यं तस्याः चरित्रं वर्तते। सा शङ्करस्य प्राप्तये तपश्चर्यां करोति। सा प्रतिदिनं शङ्करस्य आराधनाय गच्छति पूजायै गच्छति। सा चिन्तयति यत् मम पूजया सन्तुष्टः भगवान् शङ्करः मां वधूरूपेण स्वीकरिष्यति किन्तु सा पश्यति यत् देवैः प्रेषितः कामदेवः शङ्करेण भस्मसात् विहितः। क्रोधं प्रभो संहर संहरेति यावत् गिराख्ये मरुतां चरन्ति तावत् स वह्निर्भवनेत्र जन्म भस्मावशेषं मदनं चकार। देवैः कामदेवः प्रेषितः शङ्करस्य समाधिभङ्गाय। देवाः चिन्तयन्ति स्म यद् शङ्करस्य समाधिभङ्गः यदि भवति असौ पार्वतीं परिणयति पार्वत्या सह विवाहं करोति। अनयोः पार्वती शङ्करयोः यः पुत्रः प्रादुर्भविष्यति स अस्माकं सेनापतिर्भविष्यति स तारकासुरं पराजयिष्यति तारकासुरस्य वधम् असौ करिष्यति इति चिन्तयित्वा देवाः कामदेवं प्रेषितवन्तः शङ्करस्य समाधिभङ्गाय। किन्तु शङ्करेण दृष्टं यत् कामदेवः शरसन्धानं करोति यावत् देवाः आकाशात् चीत्कुर्वन्ति यत् प्रभो क्रोधः संवरणीयः तावता एव कालेन शङ्करस्य तृतीयनेत्रात् प्रस्फुटितः वह्निः कामदेवं भस्मावशेषं चकार। एतादृशम् अद्भुतं वर्णनं कृतं। तत्र कालांशः कियन् लघु
देवा चीत्कारम् अपि कर्तुं नैव प्राभवन्। तेषां मुखात् कण्ठात् प्रभो क्रोधः संवरणीय इति ध्वनिरपि न निर्गतः। ततः प्रागेव शङ्करस्य ततीय नेत्रात् स्फुटितः वह्निः कामदेवं भस्मसात् अकरोत्। पार्वत्या दृष्टं, साक्षात् दृष्टं तया यत् मम समक्षमेव शङ्करेण कामदेवः भस्मसात् कृतः। अतएव रूपेण लीलया शारीरिक सौन्दर्येण शङ्करस्य प्राप्तिर्न भवति। पावन हृदयेन तपश्चर्यया सह प्राप्तुं शक्यते इति पार्वती तदानीम् अनुभूतवती। अनन्तरं कठिनां तपश्चर्याम् असौ कृतवती। पंचमे सर्गे यादृशं पार्वत्याः तपश्चर्यायाः वर्णनं कालिदासेन कृतं तद् अद्भुतं वर्तते। कठिना तपश्चर्या, उपवासं करोति, भोजनं त्यक्तवती, केवलं पर्णान् भक्षयति। वृक्षाणां ये पर्णाः सन्ति, लीव्स्, तान् भक्षयति। अनन्तरं तेषामपि सेवनम् असौ त्यक्तवती। तदानीं तस्याः नाम अपर्णा इति संजातं। पर्णमपि नैव अत्ति, पर्णमपि नैव अश्नाति, खादति वा, तादृशी अपर्णा सा संजाता। अनन्तरं पार्वत्याः भावपरीक्षायै शङ्करः वटुवेषं धृत्वा तस्याः समक्षं प्रादुर्भवति। अत्यन्तमेव रोचकः संवादः ब्रह्मचारी वटोः पार्वत्याः सह वर्तते। असौ शङ्करस्य निन्दां करोति। भगवान् शङ्करः साक्षात् शङ्करः वटुरूपं धृत्वा पार्वत्याः समक्षं शङ्करस्य निन्दां करोति। पार्वती अत्यन्तमेव कुपिता, कथयति यत् इतः भवान् अपसरतु अथवा अहमेव गमिष्यामि। तदानीं शङ्करः स्वकीयं रूपम् आस्थाय तस्याः हस्तं जग्राह। अहं प्रसन्नोऽस्मि, अद्य प्रभृति तव तपश्चर्यया अहं प्रसन्नः, तव अहं दासः संजातः इति। भक्तानां दासः भगवान् संजायते इति तपसा भगवान् अपि जेतुं शक्यते। काचन स्त्री अपि स्वतपश्चर्यया ईश्वरं प्राप्तुं शक्नोति इति नायिकायाः चरित्रं वर्णयता कालिदासेन तत्र स्त्रीणां कृते इयं प्रेरणा तत्र प्रदत्ता वर्तते। एतादृशं महाकाव्यं कुमारसम्भवं महाकाव्यं वर्तते। द्वितीयं महाकाव्यं कालिदासस्य रघुवंश महाकाव्यं वर्तते। एतदपि महाकाव्यं विलक्षणं महाकाव्यं वर्तते। अत्र कश्चन एकः नायकः नास्ति, बहवः नायकाः अत्र सन्ति। समग्रस्य रघुवंशस्य नायकानां नाना चरित्राणि अत्र, ए गैलेक्सी ऑफ कैरेक्टर्स अत्र स्थापितानि, वर्णितानि। दिलीपात् अग्निवर्णं यावत् बहवः राजानः रघुवंशे प्रादुर्बभूव। तो एकस्य वंशस्य उत्थानं पतनं, वंशस्य उत्थानं कथं भवति, वंशस्य पतनं कथं भवति इति कालिदासेन अत्र प्रदर्शितं। ये राजानः चारित्र्येण उत्कृष्टाः सन्ति, ये प्रजापालकाः सन्ति, तेषां चरित्रेण वंशस्य उत्थानं भवति। ये कामुकाः भोगलिप्सवः सन्ति, व्यभिचारिणः सन्ति, एतादृशानां राज्ञां कर्मभिः वंशस्य पतनं भवति इति कालिदासेन अत्र प्रदर्शितम्। अग्निवर्णस्य चरित्रं तादृशं वर्णितम्। अन्तिमे 19तमे 19th कैंटो 19तमे सर्गे यद् असौ तादृशा भोगलिप्सु आसीत् यद् राजयक्ष्म रोगेण आक्रान्ता मृतः असौ। किन्तु अग्निवर्णस्य मरणानन्तरं तस्य राज्ञी राज्यम् अकरोत्, स्त्री राज्यं करोति इत्यपि कालिदासेन तत्र राज्ञी राज्यं विधिवदशिषत् भर्तुरव्या हताज्ञा। अग्निवर्णस्तु मृतः, भोगलिप्सया असौ मृतः, किन्तु तस्य या महिषी, पट्टमहिषी राज्ञी आसीत् सा शासनं करोति। अतः वंशस्य नाशः न भवति, तत्र नैरन्तर्यं भवति इति कालिदासः प्रदर्शयति। अत्र दिलीपस्य चरित्रं रघो महच्चरित्रं वर्तते, रामस्य चरित्रं समग्रमपि रामायणम् एकशात् सर्गादारभ्य 15 सर्गं यावत् कालिदासेन अत्र प्रस्तुतं। समग्रस्य भारतस्य वर्णनम् अत्यन्तमेव भव्यं वर्णनं भारतदेशस्य कालिदासेन अत्र विहितं। रघो दिग्विजय प्रसंगे 4थे सर्गे केरलात् काश्मीरं यावत् कामरूपात् गौडदेशं यावत् समग्रस्य भारतस्य
भव्या छविः अत्र वर्णिता। अतएव कालिदासः अस्माकं राष्ट्रकविः कीर्तितः। पुष्पकविमानात् यदा रामः रावणविजयानन्तरम् अयोध्यां परावर्तते, रिटर्न्स्, तदा पुष्पकविमानात् समग्रा धरित्री कथं प्रतीयते इति एकस्य दृश्यस्य वर्णनं कालिदासेन अत्यन्तमेव रमणीयं तत्र विहितं। काचन महती काव्यकला कालिदासस्य परिकल्पना तादृशी तत्र वर्तते यदसौ बहूनां कवीनां समग्रायाः कविपरम्परायाः प्रेरकः सञ्जातः। अतएव कविकुलगुरुः इति असौ कथ्यते। अस्मिन् रघुवंश महाकाव्ये अजस्य चरित्रं वर्णितं। प्रेम कीदृशं भवति। अजस्य इन्दुमत्या सह प्रेम, अद्भुतं प्रेम अनयोः दम्पत्योः आसीत्। इन्दुमत्या स्वयंवरः वर्णितः। इन्दुमती केवलम् अजं कामयते। बहवः समग्रायाः धरित्र्याः राजानः तत्र आगच्छन्ति। तत्रापि कालिदासेन इन्दुमती स्वयंवर प्रसंगे समग्रस्य भारतदेशस्य ये नानावंशगताः राजानः सन्ति तेषां वर्णनं कृतम्। अनन्तरम् इन्दुमती अजस्य कंठे मालां तत्र स्थापयति, मालां परिदधाति। अजस्य विवाह इन्दुमत्या संजायते, किन्तु इन्दुमती दुर्भाग्यवशात् दिवंगता भवति। अजः तादृशं विलपति, करुणक्रन्दनं करोति। तस्य करुणक्रन्दने करुणरसस्य प्रवाहः कालिदासेन अत्यन्तमेव मार्मिकरूपेण तत्र प्रवाहितः। कुमारसम्भवेपि रतिविलापस्य प्रसङ्गः अत्यन्तमेव कारुणिकः प्रसङ्गः वर्तते। कामदेवस्य निधने सञ्जाते रतिः विलपति, तथैव अत्र इन्दुमत्याः निधने सञ्जाते अजः विलपति। अत्यन्तमेव करुणायाः कीदृशः कविः कालिदासः वर्तते। असौ केवलं शृङ्गारस्य कविः न वर्तते। भारतस्य यद् भव्यं भूतं भविष्यं वर्तते तत्सर्वं तेन वर्णितं। सर्वे रसाः तस्य काव्ये सन्ति। केवलं शृङ्गारी कविः असौ नैव वर्तते। एतादृशं रघुवंश महाकाव्यं तस्य वर्तते। धन्यवादः संगम हिंदी मैगजीन ग्रुप, प्रोफेसर राधा वल्लभ त्रिपाठी च। इदानीं देवनाथ महोदय धन्यवादः समर्पणं करोति। नमस्तेभ्यः। सिंहपुर संस्कृतभारत्याः संस्कृत सप्ताहोत्सवस्य अन्तिमभागे वयं प्रवेशितवन्तः। गत 8 दिनेषु एतस्य संस्कृतोत्सवस्य विभिन्नैः कार्यक्रमैः वयम् आनन्दिताः। संस्कृत वाङ्मय सुखयात्रायां विहरितवन्तः च। अस्मिन् रङ्गे अनेकाः कलाकाराः नाटकं, कथा, संगीतं, भाषणं, संवादः इत्यादयः बहु कुतूहलेन आनन्देन सुलभतया अवगमनपूर्वकं साधितवन्तः। एतेषां सर्वेषां कृते मम शुभाशयाः, अभिनन्दनानि च। बहूनां जनानां साहाय्येन, परिश्रमेण, समर्थनेन एव एतादृशं महत् कार्यं साध्यते इति वस्तुस्थितिः। सिंहपुर श्री रामकृष्णा मिशन मठाधिपतिः पूज्य श्री संचित्तानंद स्वामी वर्यः संस्कृतोत्सवस्य उद्घाटनं कृत्वा अनुग्रह भाषणेन आशिषं वदति स्म। स्वामी वर्यस्य पादाभ्याम् अस्माकं विनयशील प्रणामः। संस्कृत भारत्याः अखिल भारतीय विश्वच संपर्क प्रमुखः डॉक्टर श्री नंदकुमार महोदयः, संस्कृत भारत्याः अखिल भारतीय मंत्री श्री
सत्यनारायण महोदयः, सिंहपुर संस्कृत भारत्याः संस्थापकः डॉक्टर श्री मल्लाडी श्रीनिवास शास्त्री महोदयः, ते सर्वे सर्वदा सर्वविधा अस्मान् मार्गदर्शनं समर्थनं प्रोत्साहं च कुर्वन्तः सन्ति। तेषां सर्वेषां कृते सिंहपुर संस्कृत भारत्याः पक्षतः कृतज्ञतापूर्वक धन्यवादं प्रकटयितुम् इच्छामि। बहवः धन्यवादाः महाशयाः। सिंगापुर इंडियन हाई कमिश्नर श्री पी कुमरन महोदयः, सिंगापुर हिंदू एंडोवमेंट बोर्ड सीईओ श्री राजाशेखर महोदयः, एतौ महोदयौ अस्मिन् अवसरे विशेष शुभाशयाः समर्थनं च प्रेषितवन्तौ। तयोः प्रोत्साहेन सुवचनेन च वयं बहुधा प्रेरिताः। तयोः कृते कृतज्ञतां धन्यवादाः च समर्पयामि। अर्धशतोत्तर जनाः मिलित्वा एतत् कार्यं नीतवन्तः। बालाः, युवयुवतयः, छात्राः, शिक्षकाः, अन्य कार्यकर्तारः सर्वे मिलित्वा सम्भूय एतस्य उत्सवस्य कार्यक्रमाणाम् आचरणं समीचीनतरं निर्वर्तितवन्तः। एतेन वयं सर्वे महान् सन्तोषम् अनुभवामः। किञ्चित् गर्ववचनमपि वक्तुं शक्नुमः। सिंहपुर संस्कृत संस्थायाः भविष्यं तेषां हस्ते सुरक्षितम् अस्ति इति। विशेषतया अस्मिन् संस्कृतोत्सवस्य सफलताम् अहं शिक्षकाणां कृते समर्पयितुम् इच्छामि। शिक्षकाः अस्माकं संस्थायाः प्रधानस्तम्भः, एकं बृहत् मूलस्तम्भः। स्वस्य कार्याणां मध्ये गृहकार्यम्, उद्योगकार्यं, शिक्षणकार्यं, स्वस्य वर्धनार्थं पठनकार्यम् एवं बहूनां कार्याणां मध्ये ते सर्वे सप्ताहोत्सवार्थं बहु परिश्रमेण, बहु प्रयत्नेन स्वस्य समयार्पणं कृत्वा इदं कार्यभारं धृत्वा सफलतां प्राप्तवन्तः। सर्वेषां शिक्षकाणां कृते मम अनन्तकोटि कृतज्ञतापूर्वक धन्यवादाः। अस्माकं संस्थायाः द्वितीयस्तम्भः छात्राः। तेषाम् उत्साहं तु अद्वितीयम्। ते बहु कुतूहलेन आदरेण सप्ताहोत्सवे सहभागं स्वीकृतवन्तः। तेषां श्रद्धता, प्रसक्तिः, कार्यनिष्ठा च श्लाघनीयाः। यद्यपि तेषां प्रथमलक्ष्यदृष्टिः परीक्षायाम् अस्ति, तथापि ते कार्यक्रमाय समयं दत्वा अधिक श्रद्धया पूर्णाभ्यासं, पूर्वसिद्धतां च कृतवन्तः। तेषां कृते बहवः धन्यवादाः। अस्मिन् वर्षे विशेषतया सिंहपुर GIIS ग्लोबल इंडियन इंटरनेशनल स्कूल छात्राः, संगम हिंदी पत्रिकायाः सदस्याः च संस्कृतोत्सवे सहभागं नीत्वा शोभितवन्तः। तेषां योगदानं कृतज्ञतापूर्वकं स्मर्यते। अस्माकं
तृतीयस्तम्भः कार्यकर्तारः। यथा शिक्षकाः तथा सर्वे कार्यकर्तारः अपि स्वयं सेवकाः। तेषां संस्कृते आसक्तिरस्ति, प्रीतिरस्ति, तदर्थमेव ते सर्वदा संस्कृतसेवायाम् आनन्देन संमग्नाः सन्ति। तेषां कृते धन्यवादं वक्तुम् इच्छामि। ये श्रोतारः प्रेक्षकाः अत्र विद्यमानाः सन्ति, भवन्तः सर्वे अस्माकं चतुर्थः स्तम्भः। भवतां प्रोत्साहेन वयं प्रसन्नमुखेन कार्यं कर्तुम् उद्युक्ताः भवामः। भवतां सर्वेषां कृते बहवः धन्यवादाः। अन्ते मम प्रार्थना द्वयम् अस्ति, तदुक्त्वा विरमामि। प्रथमदिने नन्दकुमारमहोदयः स्वस्य उपदेशभाषणे उक्तवान्, संस्कृतक्षेत्रप्रयाणारम्भे प्रथमसोपानं संस्कृतेन सम्भाषणम् इति भवति। अतः तदनुसार अहम् अद्य एका प्रार्थना समर्पयामि। सर्वे प्रतिदिनं संस्कृतेन किञ्चित् वक्तुं प्रयत्नं कुर्वन्तु। सहछात्रेण सह, मित्रबन्धुजनैः सह, अन्य कार्यकर्तृभिः सह प्रतिदिनं स्वल्पकालं संस्कृतेन सम्भाषणं कुर्वन्तु। तेन सम्भाषणकौशलं प्राप्स्यते, आत्मविश्वासमपि वर्धेत। मम द्वितीय प्रार्थना। सर्वे जानन्ति स्वयं सेवकानां साहाय्येन एव अस्माकं संस्था प्रचलति। यथा संस्थायाः वर्धनं भवति, तथा कार्यकर्तॄणां संख्या अपि वर्धेत। ह्यः डॉक्टर मल्लाडी श्रीनिवास महोदयः उक्तवान्, प्रतिवर्षं नूतन कार्यकर्तॄणाम् आवश्यकता अस्ति। निर्वहण विषये नव नेतॄणाम् उद्भावनमपि आवश्यकम् इति उक्तवान्। ये अद्य छात्राः सन्ति, ते भाविनिकाले कार्यकर्तृ भूत्वा संस्कृतसेवायां योजयन्तु। संस्कृतमातृसेवायां निमग्नाः आनन्दम् अनुभवन्तु इति मम प्रार्थना। तावदेव। पुनः सर्वेषां कृते मम धन्यवादाः। वदतु संस्कृतं, जयतु संस्कृतम्। धन्यवादः देवनाथ महोदय। इदानीं क्रीडासमयः। अस्मिन् सप्ताहस्य अन्तिमं प्रश्नमञ्चं क्रीडामः। प्रश्नमञ्चं क्विज़िस् इति ऐप् माध्यमे क्रीडामः। अत्र स्लैड् मध्ये प्रश्नमञ्चस्य केचन विषयाः सन्ति, तान् अधिकृत्य क्रीडन्तु। हस्तन प्रश्नमञ्चस्य विजिताः के इति पश्यामः वा? प्रश्नमञ्चस्य विजिताः अभिनन्दनानि। सर्वे विजिताः saptah2021@gmail.com ईमेल् प्रतिसन्देशम् एकं प्रेषयन्तु। इदानीम् अद्यतन प्रश्नमञ्चस्य लिङ्क् अपि च पास्कोड् दर्शयामि। लिङ्क् पास्कोड् च उपयुज्य क्रीडन्तु।
अद्यतनप्रश्नमञ्चस्य फलितांशस्य प्रकटनं श्वः SPS वेब्सैट् मध्ये अपि च SPS बुलेटिन् वाट्साप् ग्रुप् मध्ये भविष्यति. Results of today's quiz will be announced tomorrow on SPS website as well as SPS Bulletin WhatsApp group. इदानीम् ऐक्यमन्त्रम्. यं वैदिका मन्त्रदृशः पुराणा इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन् इति बौद्धजैनाः सच्छ्री अकालेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः. Before we close, from all of us here in Samskrita Bharati Singapore, we wish you a very happy National Day. एतेन सिंहपुर संस्कृतभारत्याः 2021 संस्कृतोत्सवस्य समापनं भवति. सिंहपुर संस्कृतभारत्याः पक्षतः सर्वेषां बहवः धन्यवादः. पुनर्मिलामः. With this, we have come to the end of the Samskrita Saptahostavam. On behalf of Samskrita Bharati Singapore, a very big thank you to all of you. We will see you in our next event. Dhanyavadah. Vadatu Samskritam, Jayatu Samskritam.